महाभारतम् कीचकवधः। अनन्तरदिने प्रभाते एव कीचकः प्रासादम् आगत्य द्रौपद्या मिलित्वा ताम् उद्दिश्य अये, ह्यः मम पराक्रमः दृष्टः खलु भवत्या। राजसभायां भवती मया पादेन प्रहृता चेदपि केनापि आक्षेपः न कृतः। अयं विराटः नाममात्रेण राजा, पूर्णा सेना तु मम वशे एव अस्ति। वस्तुतः अहम् एव राजा अस्मि। तादृशीन मया सेविष्यमाणा भवती आत्मानं धन्यां भावयतु। भवत्यै प्रत्यहं 100 सुवर्णनाणकानि दास्यामि। भवत्याः सेवार्थं शताधिकान् सेवकान् सेविकाः च नियोजयिष्यामि। भवत्यै एकं सुन्दरं रथम् अपि दास्यामि। कृपया मयि प्रसन्ना भवतु भवती इति पुनः पुनः याचितवान्। यदि भवान् माम् अपेक्षते तर्हि भवता मया उच्यमानाः नियमाः अवश्यम् अङ्गीकरणीयाः। एषः विषयः राजसभां प्रति कदापि न गच्छेत्। भवतः अनुजाः अपि न जानीयुः। रहस्योद्घाटनं भवति चेत् गन्धर्वाः विषयं जानन्ति इत्येव भयं मम। अतः मम नियमम् अङ्गीकरोति चेत् अहं भवतः वशा भविष्यामि इति उक्तवती द्रौपदी। तदा कीचकः उक्तवान्, भवती चिन्तां मा करोतु। गन्धर्वाः अपि यथा न जानीयुः तथा रहसि अहं भवत्याः समीपम् आगमिष्यामि इति। तच्छ्रुत्वा द्रौपदी उक्तवती, नृत्यशालायां रात्रौ कोऽपि न भवति। अन्धकारः यदा गाढः भवति तदा भवान् तत्र आगच्छतु। आवयोः तत्र मेलनं केनापि न ज्ञायते इति। पश्चात् द्रौपदी तत्सर्वं भीमम् उक्तवती। मूर्खः कीचकः सैरन्ध्र्याः आह्वानं नाम मृत्योः स्वागतीकरणम् इति न ज्ञातवान् एव। सन्तोषे निलीनः सः तद्दिनं कथम् अतीतम् इत्येव न ज्ञातवान्। अपरत्र भीमे अपि कीचकस्य वधविषये महान् उत्साहः दृष्टः। सः द्रौपदीम् उद्दिश्य, प्रिये, यदि अहं तं रहसि हन्तुं न शक्नोमि तर्हि सर्वेषां पुरतः एव तं मारयिष्यामि। ततः साक्षात् गत्वा दुर्योधनम् अपि मारयिष्यामि। धर्मराजः अत्रैव विराटस्य सेवां कुर्वन् वसतु नाम इति उक्तवान् वीरावेशेन। द्रौपदी तस्य कोपं शमयन्ती उक्तवती, भवतु, तद्विषये अग्रे चिन्तयामः। अधुना भवान् रहसि एव तं कीचकं मारयतु। एतेन प्रकारेण कार्यं साधितं चेत् केऽपि अस्मान् न अभिजानन्ति इति। भवत्या उक्तमपि युक्तमेव अस्ति। अद्य रात्रौ सः यथा मां न अभिजानीयात् तथा तं मारयिष्यामि इति उक्तवान् भीमः। तस्य रात्रौ हरिणस्य आगमनं निरीक्षमाणः व्याघ्रः इव भीमः कीचकं निरीक्षमाणः नृत्यशालायां जागरूकः सन् उपविष्टवान्। कीचकः अपि विविधैः विभूषणैः आत्मानम् अलङ्कृत्य शीघ्रमेव सैरन्ध्रीं द्रष्टुकामः नृत्यशालां प्रविष्टवान्। भीमः मञ्चे शयानः आसीत्। कीचकः हस्तेन तं स्पृशन्, प्रिये, मम अन्तःपुरस्य स्त्रियः मां त्रिपुरसुन्दरं मन्यन्ते। शताधिकाः दास्यः मम सेवार्थं सदा सज्जाः भवन्ति तत्र। ताः अन्तःपुरं सुन्दरतया अलङ्कृत्य मम प्रतीक्षायाम् एव भवन्ति। तादृशः अहम् अस्मिन् घनान्धकारे भवत्याः निमित्तम् अत्र आगतः अस्मि इति उक्तवान्। तदा भीमः, भवान् सुन्दरः इति विषये नास्ति संशयः। तथैव भवान् एतादृशं स्पर्शानुभावम् अपि ऐदम्प्राथम्येन प्राप्तवान् इति विषये अपि नास्ति संशयः इति वदन् मञ्चात् उत्थाय
सिंहः गजम् इव अहं भवन्तं मारयिष्यामि। अद्य भवतः पीडातः सैरन्ध्याः मुक्तः इति वदन् कीचकस्य शिखां गृहीत्वा आकृष्टवान्। कीचकः स्वशिखां मोचयित्वा भीमेन सह युद्धम् आरब्धवान्। जेतव्यमिति द्वौ अपि परस्परं हस्ताभ्यां प्रहरन्तौ, नखैः नखन्तौ, दन्तैः दशन्तौ च भीकररूपेण युद्धं कृतवन्तौ। कीचकेन पूर्णशक्त्या ताडिते सत्यपि भीमः स्तम्भात् तथैव तिष्ठति स्म। तयोः घोरयुद्धेन नृत्यशाला कम्पिता जाता। युद्धसमये भीमः पादेन प्रहृत्य कीचकं पातितवान्। पतितस्य अचलस्य कीचकस्य वक्षस्थलं बलेन प्रहृतवान् भीमः। अनन्तरं तम् उन्नीय सम्यक् भ्रामयित्वा तस्य गलं निपीडितवान् सः। अन्ते जङ्घया तं प्रहरन् मृगं सिंहः यथा तथा निर्दयं मारितवान्। पश्चात् तस्य हस्तं पादं शिरः च शरीरस्य अन्तः पूरयित्वा मांसपिण्डमिव कृत्वा क्षिप्तवान्। तादृशं कीचकस्य शवं भीमः द्रौपदीं प्रदर्श्य, भवतीम् अपेक्षितवतः सर्वस्य अपि एतादृशी एव गतिः भविष्यति इति उक्त्वा पाकशालां प्रति गतवान्। अनन्तरं द्रौपदी नृत्यशालायाः रक्षकान् उत्थाप्य, नृत्यशालायां गन्धर्वाः कीचकं मारितवन्तः सन्ति, गत्वा पश्यन्तु इति उक्तवती। आश्चर्यम् अनुभवन्तः ते दीपं गृहीत्वा धावन्तः गत्वा नृत्यशालां प्रविश्य भीकरतया दृश्यमानं विकृतं कीचकस्य शवं दृष्ट्वा हस्तपादादिकं किम् इत्येव न अभिज्ञातवन्तः। तदा तत्रैव विद्यमानाः कीचकस्य बान्धवाः रोदनम् आरब्धवन्तः। पिण्डीभूतं कीचकस्य शवं दृष्ट्वा ते कम्पिताः। शवं संस्कारार्थं नयन्तः उपकीचकाः स्तम्भम् आश्रित्य स्थितवतीं द्रौपदीं दृष्टवन्तः। एतस्याः निमित्तम् एव अस्माकम् अग्रजः प्राणान् त्यक्तवन्तः। अतः शवेन सह एताम् अपि दहामः चेत् तस्य आत्मनः तृप्तिः भविष्यति इति विचिन्त्य विराटस्य अनुमतिं प्रार्थितवन्तः। निराकरणात् भीतः विराटः तेभ्यः अनुमतिं दत्तवन्तः। उपकीचकाः कीचकस्य शवेन सह द्रौपदीं बद्ध्वा श्मशानं प्रति प्रस्थितवन्तः। मार्गे द्रौपदी, भोः जय जयन्त विजय जयत्सेन जयद्वल, एते कीचकाः मां बद्ध्वा नयन्तः सन्ति, मां रक्षन्तु इति उच्चैः स्वपतीन् तेषां रहस्यनामभिः आहूतवती। तदा एव शयितवान् भीमः द्रौपद्याः आक्रन्दनं श्रुत्वा उत्थाय, सैरन्ध्रि, भयं मास्तु, एषः अहम् आगच्छन् अस्मि इति उच्चैः उक्त्वा वेषं परिवर्त्य दुर्गस्य भित्तिम् उल्लङ्घ्य श्मशानं प्रति धावितवान्। तेन श्मशानं यावत् प्राप्तं तावता चिता सज्जीकृता आसीत्। भीमः तत्र गत्वा एकं महावृक्षं समूलम् उत्पाट्य तेनैव सर्वान् प्रहृतवान्। तं दृष्ट्वा सर्वे अहो गन्धर्वः आगतः इति वदन्तः द्रौपदीं तत्रैव परित्यज्य नगराभिमुखं धावितवन्तः। भीमः तान् 5,000 जनान् अनुसृत्य मारितवान्। पश्चात् प्रत्यागत्य द्रौपदीं मोचयित्वा, भवती निश्चिन्ता अन्तःपुरं गच्छतु, अहं पाकशालां प्रति गमिष्यामि इति उक्तवान्। शवरूपं प्राप्य काष्ठवत्पतितान् उपकीचकान् अन्तःपुरं गच्छन्तीं सैरन्ध्रीं च दृष्ट्वा जनाः विराटराजस्य समीपं गत्वा, महाराज, सैरन्ध्र्याः कारणेन एव सर्वे कीचकाः परलोकं गतवन्तः सन्ति। सा पुनः नगरं प्रत्यागच्छन्ती अस्ति। सा बहुरूपवती अस्ति। तस्याम् अनुरागं प्राप्नुवतां सर्वेषाम् एषा एव गतिः भविष्यति। तथा सति अस्माकं नगरस्य एव नाशः भविष्यति।
अस्याः कारणेन अस्माकं कापि हानिः यथा न स्यात् तथा भवता करणीयम् इति उक्तवन्तः। एकस्यां चिन्तायाम् एव सर्वेषां कीचकानां दहनव्यवस्थां कारयित्वा विराटराजः पत्न्याः सुदेष्णायाः समीपं गत्वा केनापि उपायेन एतां सैरन्ध्रीं भवती इतः प्रेषयतु। तस्याः पतयः गन्धर्वाः क्लेशं जनयेयुः इति भीतिः मम। साक्षात् ताम् एव तं विषयं निवेदयितुम् अशक्नुवन् भवत्याः द्वारा अहं सूचयन् अस्मि इत्यपि तां सूचयतु इति उक्तवान्। सचेलस्नानं कृत्वा प्रत्यागच्छन्तीं द्रौपदीं दृष्ट्वा गन्धर्वाणां भयेन केचन पलायनं कृतवन्तः, अन्ये केचन हस्ताभ्यां नेत्रे पिहितवन्तः। यदा सा पाकशालासमीपम् आगतवती तदा भीमः द्वारस्य समीपे मदगजः इव स्थितवान् आसीत्। तं दृष्ट्वा द्रौपदी मन्दम् उक्तवती, मां रक्षितवते गन्धर्वसार्वभौमाय नमो नमः इति। भवत्याः सेवाकाङ्क्षिणः ये अत्र अटन्ति स्म ते सर्वे मोक्षं प्राप्तवन्तः सन्ति इति भीमः उक्तवान् विनोदेन। ततः द्रौपदी नृत्यशालासमीपं गतवती। तत्र राजकुमारीः नृत्यं पाठयन्तम् अर्जुनं दृष्टवती। गच्छन्तीं द्रौपदीं दृष्ट्वा अर्जुनः राजकुमार्यः च तस्याः समीपम् आगत्य महतीम् आपदं तीर्णवतीं ताम् अभिनन्दितवन्तः। सैरन्ध्री, कथं भवती रक्षिता? ते दुष्टाः कथं मृताः इति अर्जुनः द्रौपदीं पृष्टवान्। हे बृहन्नले, अधुना सर्वं पृच्छति किम्? पूर्वमेव ज्ञातं चेदपि भवती किं वा अकरिष्यत्? अन्तःपुरे महिलाभिः सह सुखेन जीवन्ती एतां विस्मृतवती भवती अधुना विवरणं प्रष्टुम् आगता अस्ति खलु इति उपहासमिश्रितेन स्वरेण पृष्टवती द्रौपदी। अये सैरन्ध्री, मां तादृशीं निर्दयां मन्यते किं भवती? सख्याः भवत्याः दुःखं भवति चेत् मम दुःखं न भवति किम्? एकस्य मनः अपरः कथं वा ज्ञातुं शक्नोति इति खेदेन उक्तवान् अर्जुनः। ततः द्रौपदी राजकुमारीभिः सह यदा अन्तःपुरं प्राप्तवती तदा सुदेष्णा पत्युः सूचनानुसारं ताम् उक्तवती, भोः सैरन्ध्री, भवतीतः भवत्याः पतिभ्यः गन्धर्वेभ्यः च महाराजः नितरां भीतः अस्ति। भवत्याः रूपं दृष्ट्वा सर्वे मोहिताः भवन्ति। तदा कुपिताः गन्धर्वाः सर्वान् मारयन्ति च। अतः कृपया भवती इतः अन्यत्र कुत्रापि गच्छतु। एषा महाराजस्य सूचना इति। हे मातः, इतः परं केवलं 13 दिनानि यावत् मह्यम् आश्रयः दातव्यः इति भवती पतिं मत्परतया प्रार्थयतु। अनन्तरं गन्धर्वाः मां नेष्यन्ति। पश्चात् महाराजः, तस्य बान्धवाः, मित्राणि च सुखेन जीवितुं शक्नुवन्ति इति प्रार्थितवती द्रौपदी। महावीरः कीचकः तस्य सर्वैः अनुजैः सह मृतः इति वार्तां श्रुत्वा विराटनगरस्य प्रजाः सर्वाः बहु खिन्नाः अभवन्। कस्याञ्चित् महिलायाः कारणेन कीचकः गन्धर्वैः मारितः इति वार्ता सर्वत्र देशे विदेशेषु च प्रसृता। अपरत्र तस्मिन् एव समये दुर्योधनस्य गूढचराः पाण्डवान् अन्विष्यन्तः अनेकान् देशान्, पर्वतान्, यात्रास्थानानि, ग्रामान् च अटित्वा हस्तिनापुरं प्रत्यागत्य पाण्डवाः कुत्रापि न दृष्टाः, प्रायः ते मृताः स्युः इति वदन्तः। विशेषवार्ता इति कारणेन कीचकाः गन्धर्वैः मारिताः, किन्तु आश्चर्यं नाम गन्धर्वान् केऽपि न दृष्टवन्तः इति उक्तवन्तः। गूढचराणां वार्तां श्रुत्वा दुर्योधनः सभ्याम् उक्तवान्,
पाण्डवानाम् अज्ञातवासस्य अवधिः अल्पेषु दिनेषु एव समाप्यते। अवधेः समाप्तितः पूर्वम् एव ते अस्माभिः अभिज्ञास्यन्ते चेत् ते पुनः 12 वर्षाणि वनवासार्थं गमिष्यन्ति। अतः केनापि उपायेन तेषाम् अन्वेषणं करणीयम्। मम मनसि कोऽपि उपायः न स्फुरति। भवन्तः एव कमपि उपायं सूचयन्तु इति। कर्णः दुःशासनादयः च पुनः गूढचरान् प्रेषयतु इति उक्तवन्तः। पाण्डवाः निश्चयेन जीवन्ति एव। तेषां विषयं ये सम्यक् जानन्ति तादृशान् चारान् एव प्रेषयतु अन्वेषणार्थम् इति उक्तवान् द्रोणः। भीष्मः अपि पाण्डवाः जीवन्ति एव इति निश्चित्य धर्मराजः यत्र भवति तत्र सर्वदा सुभिक्षः भवति। तत्र प्रजाः तृप्त्या धर्ममार्गेण जीवनं यापयन्ति। तत्र पर्जन्यः काले वर्षति। तादृशः देशः कः अस्ति इति अन्वेषणं कुर्वन्तु इति उक्तवान्। भीष्मस्य वचनम् अङ्गीकुर्वन् कृपाचार्यः दुर्योधनम् उक्तवान्, भीष्मेण उक्तमपि युक्तमेव। एकत्र पाण्डवानाम् अन्वेषणं प्रचलतु नाम। अपरत्र अस्माभिः युद्धस्य सज्जता अपि करणीया अस्ति। अज्ञातवासं समापयन्ति चेत् पाण्डवाः राज्यार्थं युद्धं करिष्यन्ति एव। अतः अस्माभिः ततः पूर्वमेव अस्माकं सेनाबलं धनबलं च वर्धनीयम् अस्ति। सामदानादिभिः उपायैः बलिष्ठाः दुर्बलाः च अस्माकं पक्षं प्रति आनीतव्याः। तदा एव पाण्डवान् जित्वा भवान् सुखेन राज्यसुखं भोक्तुं शक्नोति इति अनुवर्तते।